ॐ नमो भगवते वासुदेवाय। ॐ नमो नारायणाय। श्रीमन्नारायणीयं दशकम् 18 श्लोका 9। तत् दत्तं तत् दत्तं तदक्तं तद्दत्तं वरम् उपलभ्य वरम् उपलभ्य वरमुपलभ्य वरमुपलभ्य भक्तिम् एकां भक्तिम् एकां भक्तिमेकां भक्तिमेकां तद्दत्तं वरमुपलभ्य भक्तिमेकां तद्दत्तं वरमुपलभ्य भक्तिमेकाम्। गंगा अन्ते गंगा अन्ते गंगान्ते गंगान्ते विहितपदः विहितपदः कदापि देव कदापि देव गंगान्ते विहितपदः कदापि देव गंगान्ते विहितपदः कदापि देव तद्दत्तं वरमुपलभ्य भक्तिमेकां गंगान्ते विहितपदः कदापि देव तद्दत्तं वरमुपलभ्य भक्तिमेकां गंगान्ते विहितपदः कदापि देव। सत्रस्थं सत्रस्थं मुनिनिवहं मुनिनिवहं सत्रस्थं मुनिनिवहं सत्रस्थं मुनिनिवहं हितानि शंसन् हितानि शंसन् सत्रस्थं मुनिनिवहं हितानि शंसन् सत्रस्थं मुनिनिवहं हितानि शंसन्। ऐच्छिष्टाः ऐच्छिष्टाः सनकमुखान् सनकमुखान् मुनीन् पुरस्तात् मुनीन् पुरस्तात् सनकमुखान् मुनीन् पुरस्तात् सनकमुखान् मुनीन् पुरस्तात्। ऐच्छिष्टाः ऐच्छिष्टाः सनकमुखान् मुनीन् पुरस्तात् ऐच्छिष्टाः सनकमुखान् मुनीन् पुरस्तात् ऐच्छिष्टाः सनकमुखान् मुनीन् पुरस्तात् ऐच्छिष्टाः सनकमुखान् मुनीन् पुरस्तात्। सत्रस्थं मुनिनिवहं हितानि शंसन् ऐच्छिष्टाः सनकमुखान् मुनीन् पुरस्तात् सत्रस्थं मुनिनिवहं हितानि शंसन् ऐच्छिष्टाः सनकमुखान् मुनीन् पुरस्तात् तद्दत्तं वरमुपलभ्य भक्तिमेकां गंगान्ते विहितपदः कदापि देव सत्रस्थं मुनिनिवहं हितानि शंसन् ऐच्छिष्टाः सनकमुखान् मुनीन् पुरस्तात् तद्दत्तं वरमुपलभ्य भक्तिमेकां गंगान्ते विहितपदः कदापि देव सत्रस्थं मुनिनिवहं हितानि शंसन् ऐच्छिष्टाः सनकमुखान् मुनीन् पुरस्तात् तद्दत्तं वरमुपलभ्य भक्तिमेकां गंगान्ते विहितपदः कदापि देव सत्रस्थं मुनिनिवहं हितानि शंसन् ऐच्छिष्टाः सनकमुखान् मुनीन् पुरस्तात् तद्दत्तं वरमुपलभ्य भक्तिमेकां गंगान्ते विहितपदः कदापि देव सत्रस्थं मुनिनिवहं हितानि शंसन् ऐच्छिष्टाः सनकमुखान् मुनीन् पुरस्तात्।